स्पष्टं भवति न वा? वायुसंहितावचने यत् कश्चित् विरोधाभासः अत्र प्रतीयते तन्निराकृतम्। तत्र एकैकस्य देवस्य ब्रह्मादीनाम् एकैकस्मिन् व्यूहत्रयं परिकल्प्य एकैकस्य प्राधान्येन यदि जग सृष्टिस्थितिलय इत्यादीनां विचारः क्रियते तदानीम् एतेषां तत्र तुरीयः तत्तु भवति परमशिव एव। तत्र सर्वथापि तत्र कश्चित् असमञ्जसः नास्ति इति स्वस्वव्यूहभूत मूर्तित्रयातीतत्वं प्रधानमूर्तिपरत्वेन परमशिवस्य निरूपणात् अतो नात्र कश्चित् विरोधः इति सर्वं समञ्जसम्। एतावता किं किमधिकरणम् आसीत्? अत्राधिकरणम्। अत्राधिकरणम् इति अशुद्धं लिखितम्। अत्ताचराचरग्रहणात् इति नवमः दशमः प्रकरणाच्च इति अनयोः भवति अत्ताधिकरणम्। इदानीं भविष्यति अत्ताधिकरणम् अत्र अत्ताचराचरग्रहणात् गुहां प्रविश्यात्मनो हि तददर्शनाद् विशेषणाच्च तत्र रामानुजमतेऽपि सूत्राणाम् अत्र एकस्मिन् अधिकरणे एतेषां समावेशः न कृतः। अत्ता जीवो वा परमात्मा वा इति सन्देहः। तत्र अत्ताचराचरग्रहणात् इत्यत्र ईदृग जगदुपसंहार रूप भोक्तृत्व कर्म निमित्तमन्ये रामानुजीयैः ये यत् आसीत् हृदं प्रवृत्तौ सुकृतस्य लोके गुहां प्रविष्टो परमे पदार्थे इति अस्य मन्त्रस्य अत्र उदाहरणं दत्तम्। एकस्तु द्वासुपर्णा सयुजा सखाया इत्यस्यापि अत्र उदाहरणम् इत्यस्य प्रमाणं कृतं, प्रमाणं दत्तम्। आनन्दतीर्थमते स यदेवासृजत सर्वं वा अत्तीति तदेतदितरेति तं तु केनापि मन्ये अत्र यस्य ब्रह्म च क्षत्रं च उभौ भवत ओदनम् इति मन्त्रम् इत्यत्र न स्वीकृतं, केवलं श्रीकण्ठाचार्येणैव तत् स्वीकृतम्। अत्ताचराचरग्रहणात् अत्तादिकरणे और प्रकरणाच्च इत्यस्मिन् कश्चित् भाष्येषु तत्र कठपल्यां केवलम् अस्माकं मते शङ्करभगवत्पूज्यपादानां भाष्येऽपि यस्य ब्रह्मचर्यक्षत्रं चोभये भवत ओदनः इति लिखितम् और अन्यत्र केनापि श्रीकण्ठाचार्येण वा तद्लिखितं मृत्युर्यस्योपसेचनम्। अन्येभ्यः रामानुजाचार्येण और आनंद तीर्थाचार्येण अपि तत् न स्वीकृतम्। गुहाधिकरणं श्वविचारेश अत्राधिकरणम् अन्तिमं किमासीत्? अत्राधिकरणं समाप्तम्। एकं सूत्रम् अस्य वर्तते। इह अधिकरणे सर्वसङ्गर्तत्वलक्षणेन सिद्धस्य परमेश्वरस्य द्वासुपर्णा इत्यादिना प्रसिद्धम्। अत्र द्वासुपर्णा सयुजा सखाया रामचंद्र महाभागा एवम् आचार्य। ये अस्माकं भाष्ये भगवता भाष्यकारेण कठोपनिषत् इत्यस्य मन्त्रम् उदाहरितम्। द्वासुपर्णा सयुजा सखाया समाने वृक्षे परिखस्वजाते तयोरन्यः पिप्पलं स्वादुवत्ति अनश्नन्नन्याभिचाकशीति। ये काठकानां मन्त्रम् एतत्। और अत्र श्रीकण्ठाचार्येण द्वासुपर्णा इति मन्त्रं लिखितं। द्वासुपर्णा श्वेताश्वतर उपनिषत् तत्र पाठभेदः अपि बहु वर्तते। और अनेन ये आनन्दतीर्थमते तत्र द्वासुपर्णा सयुजा सखाया ऋग्वेदीयः अपि ऋग्वेदीयः तत्र उदाहृतं। ऋग्वेदस्य मन्त्रम् उदाहृतं, ऋचा उदाहृतः। मन्त्राणां तत्र अर्थः सर्वेभ्यः आचार्येभ्यः भिन्नं कृतम्। अस्य तात्पर्यं भिन्नं वर्तते, तेनैव मतभेदः प्रसक्तः। अथ गुहाधिकरणम् इहाधिकरणे सर्वकर्तृत्वलक्षणेन सिद्धस्य परमेश्वरस्य द्वासुपर्णा इत्यादिना प्रसिद्धं स्वविभूति जीवसाहचर्य साहचर्यम् अभिव्यञ्जयितुम् अधिकरणान्तरम् आरम्भः। तो केषाञ्चित् मते अत्ताचराचरग्रहणात् तत्र अस्यैव तत्र उल्लेखः वर्तते। अत्ताधिकरणे गुहां प्रविष्टौ आत्मानौ हि तद्दर्शनात् ये सूत्रं किं वर्तते?
गुहां प्रविष्टौ आत्मानौ हि तद्दर्शनात् हृदं पिबन्तो सुकृतस्य लोके गुहां प्रविष्टो परमे परार्धे छाया तपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च तृणाचिकेताः इति श्रूयते अस्य विषयः गुहां प्रविष्टावात्मानौ हि दर्शनात् गुहां प्रविष्टौ अत्र गुहां प्रविष्टौ इति तत्र द्वासुपर्णा इत्यनयोः सङ्गतिर्न लगति इति श्रूयते अस्य विषयः यः सुकृतस्थाने परार्धे ब्राह्मणादिशरीरे शिवमणि सन्ति प्रस्थिता वा अस्मि स्वामिजन। अच्छा इतः अग्रे बहुधा पठ्यते 8,348 पृष्ठे गुहां प्रविष्टाव आत्मानौ हि तद्दर्शनात् इत्यस्मात् आरभ्य और संपूर्णं श्रीकण्ठभाष्यं श्राव्यताम्। जी। ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे छाया तपौ ब्रह्मविदो वदन्ति पञ्चाग्नयो ये ये चित्रणाचिकेता तृणाचिकेता इति श्रूयते अस्य विषयः। इह सुकृतस्थाने परार्धे ब्राह्मणादि शरीरे हृदय गुहायां प्रविष्टौ फलभोक्तारौ छाया तपौ इव विलक्षणौ कौ ओ कौ कौचित् कौचित् श्रूयेते तावेतौ तौ एतौ बुद्धिजीवौ जीव परमेश्वरौ वा इति संदेहः। बुद्धिजीवौ एव तौ कुतः हरितं पिबन्तौ इति भोक्तृत्वावगमात्। परमेश्वरस्य न भोक्तृत्वम् अनश्नन्नन्यो अभिचाकशीति इति दर्शनात् बुद्धिजीवयोः भोक्तृत्वं प्रसिद्धमेव। किंच जीवेश्वरयोः चेतनरूपयोः छायातपवद् अतीव वैलक्षण्यं नास्ति। बुद्धेः अचेतनत्वाद् अस्ति जीवाद् वैषम्यं तदेवं बुद्धिजीवौ इति प्राप्ते ब्रूमः जीवपरमेश्वरौ एव गुहागतौ तयोरेव तं दुर्दर्शं गूढमनुप्रविष्टं गुहातीतं गह्वरेष्ठं पुराणम् इति गुहाहितं गह्वरेष्ठं पुराणम् इति गुहाप्रवेशदर्शनम्। यदुक्तम् ईश्वरस्य न भोक्तृत्वमिति तदपि नैयुज्यते। प्राणारामं मन आनन्दम् इति ब्रह्मणोऽपि आत्मारामस्य मनोमात्रविषयस्वरूपानन्दभोगदर्शनात्। तथा पुराणञ्च आत्मशक्त्यमृतास्वादप्रमोदरसिको युवा अनन्तपरमानन्दमकरन्दमधुव्रतः इत्यादि जीवस्य स्वकर्मफलभोक्तृत्वं प्रसिद्धम्। एवञ्च तयोः भोगस्य साधारणत्वेन श्रवणेऽपि तत्र विशेषः समाश्रियते भोक्तृविशेषात्। यथा राजभृत्यौ अन्नं भुञ्जाते जाते द्वौ राजभृत्यौ अन्नं भुञ्जाते इति अत्र तत्तद् उचितान्नविशेषः। यदुक्तं तयोः न वैषम्यम् इति तन्न यतो नित्यो नित्यानां चेतनश्चेतनानाम् इत्यादि श्रुत्या नित्यत्वचेतनत्वादिना जीवेश्वरयोः साम्येऽपि वैषम्यम् स्वाभ्यां वैषम्यम् अनादिमलसम्बन्धभावाभावाभ्यां सम्भवति। यदि मलसम्बन्धस्य भावः तर्हि किं भवति ईश्वरः और यदि मलसम्बन्धस्य भावः तर्हि भवति जीवः। भवनं जी जीवेश्वरयोः साम्येऽपि सर्वदा स्वाम्ये द्वौ सुपर्णौ सयुजौ सखायः तो समानत्वं समाने वृक्षे परिशस्व जाते अत्र मल संबंध भावात् जीवः संबंध अभावात् ईश्वरः ईश्वरः याज्ञौ ज्ञाज्ञौ द्वौ जीव जा द्वौ अजौ ईशान ईशौ इत्यादि श्रुत्या ज्ञात्वा स्वातंत्रादि धर्म वैषम्यं च अवगम कयो जीवेश्वरयोः जी। ननु कथम एतयोः शरीर संबंधे समानेपि कस्यचिद् अज्ञत्वादिका अनर्थ संबंधः कस्यचिद् अनर्थाभावः इति चेत् न
सुख दुःखयोः नैकाश्रयत्वं प्रयोजकं किन्तु स्वातन्त्र्यमेव। स्वातन्त्र्यमेव सुखदुःखयोः एकाश्रयत्वम् अत्र प्रयोजकं नास्ति। समानत्वे सुखदुःखयोः एकाश्रयत्वम् अत्र मुख्यं नास्ति प्रयोजकं, किन्तु स्वातन्त्र्य अस्वातन्त्र्यमेव। स्पष्टं भवति न वा? न भवति। स्वातन्त्र्य अस्वातन्त्र्यं, स्वातन्त्र्येश तयोरन्यः पिप्पलं स्वादुवत्ति, यः अश्नाति यस्य भोक्तृत्वं तस्य कर्तृत्वमपि नूनं स्यात्। ईश्वरः न तु कर्मफल भोक्ता न तु कर्मणां कर्तृत्वम् ईश्वरस्य उभयत्र न भवति। अतएव स्वातन्त्र्यम् ईश्वरस्य, अस्वातन्त्र्यं कर्तृत्वभोक्तृत्वे अस्वातन्त्र्यं जीवस्य। इत्येव अस्य मुख्यं प्रयोजकत्वम्, अस्य मुख्यं प्रयोजकम् इत्येव वर्तते। और सुखदुःखयोः अत्र किं सुखदुःखयोः अत्र एकत्व प्रयोजकत्वं नास्ति। अग्रे श्रुति उदार्यते समाने वृक्षे पुरुषोऽनुमग्नो अनीशया शोचति मुह्यमानः जुष्टं यदा पश्यन्त्यन्यमीशमस्य महिमानम् इति वीतशोकः। इति अस्याः श्रुतेः साम्प्रदायिकोऽर्थः जीवयो जीवयोः अमनादिना कर्मनिकटेन बद्धः तत्फलभोगानुगुण मायामय बहु देखो कलेवर। अत्र अस्य एकस्तु स्पष्टः अर्थः। द्वा सुपर्णा सयुजा सखाया समाने वृक्षे परिशस्व जाते। उभयोः जीवेश्वर्योः एक सादृश्यम् एव वर्तते। यतो हि ब्रह्म एव यदि यत्र प्रतिबिम्बवादरीत्या अस्य अर्थः ऊह्यते तर्हि सुकरतया अवगम्यते। मायायां प्रतिबिम्बितः ईश्वरः, अविद्यायां प्रतिबिम्बितः ईश्वरः, प्रतिबिम्बत्वसाम उभौ यथावत् एषो सुवर्णद्वा समानः सर्वदा सामान्यं वर्तते। तो भेदः क्व वर्तते? कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व संसारित्वे भेदः। ईश्वरः तादृशः नास्ति। अत एव अत्र अनीशया शोचति। अनीशया कः? समाने वृक्षे यः मायायां प्रतिबिम्बितः ईश्वरः स तु न शोचति। स तु अनश्नन्नन्यः अविचाकशीति। तस्य न तु कर्तृत्वं न तु भोक्तृत्वम्। अविद्यायां प्रतिबिम्बितः जीवः, तस्य कर्तृत्व भोक्तृत्व परंपरा वर्तते। स अनीशया तेन कर्म अविद्या काम कर्म तारतम्येन चक्रेण पद्मद्रम्यमानः जीवः शोचति। मुह्यमानः अविद्या काम कर्म परवशः सन् स तु मुह्यति। जुष्टं यदा पश्यन्त्यन्यमीशं ईशमस्य महिमानम् इति वीतशोकः। यदानीं स अन्यम् ईशं पश्यति। ये भवता भवाटवी इत्यस्य अध्ययनं कृतं श्रीमद्भागवते? जी स्वामी चरणम। भवाटवी जी पंचमे स्कंदे। पंचमे स्कंधे स तु हंसः, यः अविज्ञात सखा ईश्वरः आसीत्, जीवः शोचति मुह्यमानः। क्व मुह्यति? भवाटव्याम्। तो भवाटव्यां तस्य अविज्ञात सखः यदानीं भवाटवीतः स तु पृथक् भवति, भवाटवीम् उत्तरति, तदानीं स्व अविज्ञात सखा ईश्वरं जानाति। तेन आभिमुख्यं तस्य भवति। यदा पश्यन्ति अन्यम् ईशम्, ईशं स्वव्यतिरिक्तं कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व अविद्या काम कर्म चक्रे परिपरिपन्तं अनीदृशम् ईश्वरं यदानीं पश्यति तदानीं स तु महिमानम् इति तस्य भावं प्राप्तः वीतशोकः। शोकं परित्यज्य। तत् शोकः कथं परित्यज्यते? तो हंसेन उपदिश्यते। कः हंसः? यः हंसः विपक्षी एव। तेन अहं भवान् न चान्यस्त्वं त्वमेवाहं विचक्षुभो न उपश्यन्ति कवयः जातु छिद्रं मनागपि एवं स मानसो हंसो हंसेन प्रतिबोधितः स्वस्थस्तद्व्यभिचारेण नष्टामाप पुनः स्मृति। हाँ?
नष्टामापमुनः इताग्रे भवता पठ्यते। अस्या श्रुतेः एतावता यत् प्रसिद्धो वर्थः साधारणतया सैव ज्ञापितमस्माभिः साम्प्रदायिको वर्थः पठ्यते। अस्याः इताग्रे जीवो नया जीवो यमनादिना निगम कर्म निगड़ेन निस्पत्तः जीवो यम अनादि कर्मणा निगड़ेन बद्धः। अच्छा जी, अनीशया पारवश्येन अस्याः श्रुतेः साम्प्रदायिकोऽर्थः जीवो जीवोऽयम् अमनादिना कर्मनिकटेन बद्धः तत्फलभोगानुगुण अनादिकर्मण जी जीवोऽयम् अनादिकर्म अनादिना कर्म निगड़ेन बद्धः। तत्फलभोगानुगुणमायामय बहुकलेवर स्तविष्टो दुर्वारतापसंघात मनुश्रवन् अनीशया पारवश्येन तद्वयोपहित उपहितुम् अकुशल एव मुह्यमानः शोचति महामोह निबंधन शोकजालाधिमग्नः वर्तते। शोक जलधिमग्नः वर्तते। सप्रेरकतया स्वजुष्टं सर्वानुग्राहकम् ईशम् उमासहितं यदा पुनः अस्य प्रसादेन पश्यति अपरोक्षेण जानाति तदा अस्य महिमानं वाटवी प्रसंगे एवं समानसो हंसो हंसेन प्रतिबोधिता मानसो हंसः अविद्यायां प्रतिबिंबितः भवति जीवः हंसः भवति बिंबभूतः अत्र ब्रह्म मायायां प्रतिबिंबितः ईश्वरः ईश्वरः अंतःकरणे प्रतिबिंबितः जीवः तो यत्र अनीशयाः मुह्यमानं शोचन्तं जीवं यदानीम् ईश्वरः अनुगृह्णाति स्वयं तु स्वतः मुह्यमानः स्वयत्नेन किमपि कर्तुं न शक्यते अत एव यं च ईश्वरेण अनुगृहीतः जीवः कीदृशः भवति स्वात्मा भेदेन प्राप्नोति अहं भवान् न चान्यस्त्वं त्वमेवाहं विचश्वभो ननौ पश्यन्ति कवयः जातछिद्रं मनागपि एवं स मानसो हंसेन प्रति इत्थं च मानसो हंसो हंसेन प्रतिबोधितः तो इति स्वातन्त्र्य परमेश्वरस्य मनुष्यादि तज्जानाति तदा अस्य महिमानं निरतिशयं भवति यदानीं जीवभावं न परित्यजति तदानीं स तु संसारी सुखित्व दुःखित्व कर्तृत्व भोक्तृत्व इत्यादि निगड़ैः अनादि संसारे निगड़ैः संसार निगड़ैः निगड़ं भवति बन्धनं वेडी इति पदवाच्यं तैः तेभ्यः निबद्धः अपहत शोकः प्राप्नोति अतः स्वतन्त्रस्य शिवस्य अनादिमुक्तस्य शरीर संबन्धेऽपि जीववत् न तद्गत दोषापत्तिः ये शरीर संबंध इत्यत्र विशेषतया ऊहनीयम् चिदचित् प्रपंच शरीरत्वं परमेश्वरस्य स्वीक्रियते केन आगमिकैः दृश्यं शरीरं यत्किमपि दृष्टा भवति दृष्टुः दृश्यं शरीरं भवति दृश्ये अद्धोत्तीर्णः शिवः पुनः अर्थं श्रद्ध प्रपंचं स्वात्मा भेदेन अवलोकयति सर्वं ममायं विभवः इत्येवं परिजानतः तो यत्किमपि प्रपंच जातं वर्तते तत्सर्वं तस्य शरीरं भवति शरीरी भवति प्रपंचोत्तीर्णः शरीरं भवति प्रपंचं
और शरीरम तस्य कस्य शरीरम परमेश्वरस्य शरीरम त्वं शंभो शंभो शशिमिहिर वक्षोरुहयुगम तवात्मानं मन्ये भगवती नवात्मानमनघम् अतः शेषशेषीत्ययमुभय साधारणतया स्थितः संबंधो वाम समरस परानंद परयोः परानंदस्य पराभट्टारिकायाः यत् नित्य अविनाभाव सामरस्यम् अखंड सामरस्यं यत् वर्तते तदैव भगवत्याः तत्सम्बन्धः वाम शिवयोः तत्सम्बन्ध एव अनादिमत् वर्तते शरीर शरीरी संबंधः अनादिमत् वर्तते अतएव शिवस्य अनादिमुक्तस्य शरीर संबंधे अपि जीववत् न तद्गत दोषापत्तिः तो शरीरी भवति जीवः शारीरं तत्र शारीरकं शारीरं भवति जीवः न शारीरः भवति जीवः शरीरं भवति ये काया शरीरादिकं तो यथा जीवः शरीर देहादि तादात्म्येन तत्तत् शरीरस्य गुणेभ्यः तत्र परिषिध्यते एवमेव परमेश्वरः परमेश्वरेऽपि शरीरत्वे सति सुखित दुःखत्वादि प्रसंगः आपद्येत भोगायतनं तत्र भोगवच्च इति लिखितं पुरा सूत्रे तत्तादृशः तादृशी अवस्था स्यात् तो परमेश्वरस्य स्थूल शरीरं जीवादिषु इव स्थूल शरीरं भोगायतनं न भवति किन्तु तत् केवलं तस्य केवलं विलासेनैव विलासमात्रम् एव तस्य शरीरत्वं भवति स्वातन्त्र्यशक्तिः तस्य भवति स्वशक्तिचक्र विभव प्रभवं शङ्करं नमः शङ्करः स्वशक्तिचक्र विभवेन प्रभूतं तर्हि एव शम्भूतं शं भवति देवी शं नाम देवी शाम्भवोपायेन एव यः स्वात्मा भेदेन प्रत्यभिज्ञायते तस्य नाम शम्भवः अच्छा ये शंभवे इत्यस्य इति पदं समीचीनं शंभवाय इति समीचीनं जी संपदा शंभवाय इति समीचीनं शंभवे इति वा समीचीनं दक्षिणीयानां पाठे नमः शंभवे च मयो भवे इति पाठः वर्तते अस्माकं नमः शंभवाय च मयो भवाय इति पाठः वर्तते संपदा यद्यप नियमेन संभवेन इति स्यात् परन्तु संभवः इत्यपि साधितं संभवः साधितमस्ति उभयमपि संपदा एकः और गुणसूत्रमस्ति तेन गुणः संभवः गुणः एव भवति संपदः तो शंभवे इति पाठः समीचीनं भवतां नहीं संभवः संपदः संभवः शंभवाय जी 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 तो शंभवाय शंभुः इत्यस्य ङेन्तं किं भविष्यति संपदः संभवे शंभु इति संभवः स संभवाय शंभु इत्यस्य ङेन्तं शंभवाय जी जी संपदा और शंभवः इत्यस्य ङेन्तं तदेव संपदा भवाय शंभवेव नहीं शंभु शब्देन संभवः साध्यते आगौ और तदनन्तरं शंभवः शब्देन संभवः शब्देन संभवाय शंभु इति शब्देन संभवे संपदा शंभु इत्यनेन शंभवे जी जी यदा उकारान्तः तथा संभवे यदा अकारान्तः तदा संभवाय रामवत् राम्यो शंभवाय रोमन जी संपदा अस्य अग्रिमः शिवार्गमणिदीपिका भागः श्वः अध्येष्यामः गुहाधिकरणम् अस्य नाम गुहाधिकरणम् तत्र गुहा इति पदे हृदयगुहा एव प्रायशः वैदिकेषु गुहा प्रविष्टः किन्तु अत्र गुहा इति जीवपर्यायत्वेन स्वीकृतं हृदयगुहा सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां तत्र यो वेद निहितं गुहायाम् इत्येव अत्र पदं सर्वेभ्यः स्वीक्रियते भासितं जननिमायया बहिः आसितं जननिमायया बिम्बमे तदनुकारी मानसम् बिम्बमे तदनुकारी मानसम् मातुरे तदुभयं च बिम्बितं मातुरे तदुभयं च बिम्बितं तावकी वपुषि यद्वयं स्थितं तावके वपुषि यद्वयं स्थितं यद्वयं स्थितं बिम्बप्रतिबिम्बयोः अपि अधिष्ठानभूता भवति एव तो बिम्बश्च यत् जन्मायया बहिः यत् बिम्बभूतं यत् वर्तते और यत् जगत जगत रूपं बिम्ब
बुद्धौ च तस्य बुद्ध्यादिषु यत् प्रतिबिम्बितं तत् उभयोः अधिष्ठानभूता भवति एव। तत्र प्रोक्तम् एकस्यां गाथायाम् उक्तं हन्तमुखं प्रतिबिम्बति दर्पणं स च दर्पणः दर्पणं यस्मिन् प्रतिबिम्बते सा चितिः कियत् निर्मला भवेत्। दर्पणे अतीव स्वच्छे निर्मले दर्पणे मुखं प्रतिबिम्बते। तादृशं स्वच्छम् अपि दर्पणं यः प्रतिबिम्बयति यस्यां चिति इत्यस्मिन् चिति चैतन्ये तादृशम् अपि दर्पणं यत्र प्रतिबिम्बते सा चितिः दर्पणादपि निर्मलतरा भवति। वारिवन्यमुकुरादिषु स्फुटा वारिवन्यमुकुरादिषु स्फुटा स्वच्छवस्तु सुकुमारिबिम्बता स्वच्छवस्तुषु कुमारिबिम्बता मन्त्रिता सह परिच्छदेन यत् मन्त्रिता सह परिच्छदेन यत् तेन बिम्बमनवीक्षितं तव। तेन बिम्बमनवेक्षितं तव। वारिवह्निमुकुरादिषु स्फुटा मुकुर इति सुस्पष्टं वह्नि इत्यस्य कश्चित् तत्र पदसङ्गतौ अत्र कश्चित् बाधा समायाति। अतः मन्मते तु वारि वारि वह्नि इति स्थाने वारिवह्निमुकुरादिषु स्थिता वारिवह्नि तत्र वह्नौ तु तत्र न भवति प्रतिबिम्बत्वम्। अत एव वारिवह्निमुकुरादिषु तथा वारिवह्निः वारि वह्नि इत्यनेन मणि इति पदं समीचीनं वर्तते। स्वच्छवस्तुषु कुमारी अर्थात भगवतीं संबोधयति। कुमारी कुत्सितं मारयति माया महाभूमिं मारयति। कुत्सितं मारयति महामाया भूमिं मारयति कुमारी। अतएव महायोगिनः परभैरवस्य शक्तिः। योगिनः केवलं मृत्युविसर्जनादिभिः स्वभगवत्याः शक्तिं स्व आत्मशक्तिम् अवलम्ब्य मायाधस्तनीयं शून्याधः शून्यप्रमातृत्वम् और शून्यप्रमा विषयं युगपदेव सर्वं परित्यजन्ते। कलया मेयेन धनं पृष्यति मेयेन धनं ये चितिवह्निः मेयेन धनं पृष्यति भस्मसात् करोति। एवं योगिनः स्वशक्त्या महायोगिनः स्वविमर्शशक्त्या परप्रमात्र शून्य यद्वा अपरप्रमात्र विलासं नाशयन्ति। मन्त्रिता सह परिच्छदेन यत् तेन बिम्बमनवेक्षितं तव। तेन तव बिम्बभावः न प्रतीयते। उभयोः अधिष्ठातृत्वं प्राक्तने श्लोके प्रोक्तं वारिवन्यादि प्रतिबिम्बसमर्पकेषु स्वच्छवस्तुषु। अत्र वह्नि इति प्रकाशपर्यायत्वेन प्रकाशे बिम्बस्य प्रकाशकत्वे सति एव प्रतिबिम्बस्य प्रकाशः भवति। अत एव वह्नि इति लिखितं। वह्न्यादि प्रतिबिम्बसमर्पकेषु स्वच्छवस्तुषु कस्यापि वस्तुनो बिम्बात्मकस्य प्रतिबिम्बं प्रतिफलति प्रतिच्छाया एव। यत्र यत्र प्रतिबिम्ब प्रतिफलनं तत्र सर्वत्रैव सत्ता अनिवार्यतया अपेक्षिता लोके। आदर्शः खड्गः रत्नस्तम्भादियो स्वच्छतया बिम्बच्छायां गृहीत्वा प्रतिबिम्बं समर्पयति स सर्वोऽपि परिच्छदरूप। परिच्छदः परितः आच्छाद्यते अनेन इति परिच्छदः निचोलः प्रतिबिम्बसमर्पक स्वच्छ वस्तु एव परिच्छदपदेन अत्र गृहीतम्। न हि प्रतिबिंब समर्पकं किमपि एतादृगवस्तु यन्मूर्तिमत् द्रव्यरूपं न स्यात् इति मूर्तिमता द्रव्येण सह प्रतिबिंब प्रतिफलनस्य मंत्रिता मंत्रः परामर्शः सोऽस्यास्ति इति भावः। अतः प्रतिबिंबग्रहणे या बिंबापेक्षा साहचर्यनियमो उपकृप्ता दृश्यते सा लोके कामं साधिका भवेत् नाम। लोके बिंबं विना प्रतिबिंबः न सिद्ध्यति।
किंतु येषा साहचर्य नियम रूप पराकांक्षा परतंत्र असमर्थ साहाय्यम न तो समर्थस्य मनस्विनः शक्तिचित स्वातंत्र्येण इच्छा रूपा प्रतिबिंबार्थम बिंबम अपेक्षते इति कल्पनम वेव हास्यास्पदम स्व यह बिंब प्रतिबिंबयोः अधिष्ठान भूता चित्तशक्ति सा तस्याः कृते प्रतिबिंबाय प्रतिबिंबनाय बिंबकल्पनम भवति इति हास्यास्पदम ततु स्वयं स्वस्मिन् स्वात्मस्वभित्तो कलयति धरणीम् आशिवान्तं जगत् स्वयं संविदा संविद्रूपिण्याः स्पन्दाकारा भित्तिः तस्मिन् स्वस्मिन् स्वात्म स्वभित्तौ शिवादि क्षित्यन्तं जगत् तस्मिन् कलयति और तस्मिन् जगति तत्र मायाधः यद्वा बुद्ध्यादिषु प्रतिबिंबितं जगत् भवति तो या संपूर्णम सृष्टि प्रपंचम। हाँ जी, अग्रे पठ्यते बॉबी जी, इता अग्रे बहुता पठ्यते। जी समझ। अतः प्रतिबिंब ग्रहणे या हि बिंबापेक्षा साहचर्य नियमो कृपिता दृश्यते सा लोके कामं साधिका भवेन्नाम किंतु ऐसा साहचर्य नियम रूप पराकांक्षा परतंत्रता असमर्थस्या सहायस्य न तो समर्थस्य मनस्विनः शक्ति चित् स्वातंत्र्य इच्छा रूपा प्रतिबिंबार्थं बिंबपेक्षेति इति कल्पनम् एव हास्यास्पदम्। अतएव त्वया बिंबं तिरस्कृत्येव प्रतिबिंबम् अनंगीकृतं तव कृते बिंब मनावश्यकम् नियम पारतंत्र अंगीकार रूप कल्मषनाक्रांता इच्छा शक्ते स्वच्छाति स्वच्छ चतुरस्र चिद्रूप प्रकाशमंतर्भाव्य स्वातंत्र्य आनंद निर्भरा विमर्श शक्तिर नहीं बिंब सव्यपेक्ष प्रतिबिंब नियम सहेत मुखम दर्पणे प्रतिबिंबति दर्पणः कुत्र प्रतिबिंबेद इति विचारक्रमे बिंब सव्यपेक्ष प्रतिबिंब स्फुरणक्रम आपेक्षिक स्थूल मालिन स्वच्छादि प्रमेयात्मक जगत्येव प्रभु न पुनर्महाप्रकाश स्वरूप चिदानंदमय परप्रमात्विति बिंब नियमः स्थूल उपेक्षणीया एवेति त्वया साधु कृतं तमुपेक्ष्येति ग्रंथकर्तुर अभिप्रायः। अत्रैते श्लोका भवन्ति। and the
Oh, yes, Bobby ji, जी स्वागतम्। भवतां धन्यवादाः। इदानीं बिम्बप्रतिबिम्बस्य तद्दिनमस्माभिः कृतं सम्यक् समयः कति जातः? 32। इदानीं स्वप्नसङ्कल्पादौ बिम्बं विनापि प्रतिबिम्बबोधनात् बिम्बस्य उपादेयत्वम् अल्पम् इति प्रतिपादयितुं प्रक्रमते। अस्माकं मते भवति निरूपस्य शब्दादेः कीदृशी प्रतिबिम्बता। तो तत्र निरूपस्य अपि स्वप्नसङ्कल्पादौ बिम्बं विनापि प्रतिबिम्बबोधात् स्वप्ने संकल्पे बिम्बं विनापि प्रतिबिम्बः उपलभ्यते। तो तत्र बिम्बस्य उपादेयत्वम् अल्पम् इति प्रतिपादयितुं प्रक्रमते। यत् स्मृतौ स्फुरति वस्तु बिम्बितम् यत् स्मृतौ स्फुरति वस्तु बिम्बितम् स्वप्नसम्प्रथनकल्पयोश्च यत् स्वप्नसम्प्रथनकल्पयोश्च यत् बिम्बवर्जमिह तन्निदर्शनात् बिम्बवर्जमिह तन्निदर्शनात् स्वस्तु त्वन्निमग्नमुदितं जगत्त्वया। त्वन्निमग्नमुदितं जगत्त्वया। अत्र बिम्बप्रतिबिम्बन्यायेन जगतः जगतः उत्पत्तिः अत्र न स्वीक्रियते, किन्तु अस्य तद् यत् स्मृतौ स्फुरति वस्तु बिम्बितं, यस्य स्मरणेन बिम्बितं वस्तुः स्मरति स्वप्न संप्रथनकल्पयोश्च यत् बिम्बवर्जम्। स्वप्ने और स्वप्न प्रथा और कल्पनायाम् अर्थात मनोरथादौ या वस्तुः स्फुरति तस्य कश्चित् बिम्बः न भवति, प्रतिबिम्बमात्रं तद्भवति। तत्र बिम्बवर्जं प्रतिबिम्बं भवति। तन्निदर्शनात् स्वन्निमगनमुदितं जगत्त्वया। त्वन्निमगनं त्वय्येव लयमेति, त्वत्तः उदेति, त्वय्येव अर्थात् अन्तराले कश्चित् बिम्बप्रतिबिम्बतारतम्येन जगतः सृष्टत्वं सृष्ट्यादिहेतुत्वं नास्ति इति प्रतिपादयति कालिदासः। अयं ग्रन्थः कालिकास्तुतिनिगर्भितः क्रमदर्शनप्रस्तावपरिचायकतया तदर्थप्रस्फुरणसहायकश्चेति कृत्वा यस्मिन् पद्ये शक्तेः सम्बोधकं पदं वर्णमात्रादिछन्दो विवशतया नोपात्तं तत्रापि महाकालकलनदक्षायाः कालीशक्त्याः स्तुतिरेव एतत् इति सम्बोधनपदाध्याहरः। त्वया बिम्बवर्जमिह तन्निदर्शनात् त्वन्निमगनं त्वयि जगत् यत्त्वयि निमग्नम् उदितं जगत्त्वया। त्वन्निमग्नम् अत्र त्वन्निमग्नम् इत्यस्मिन् मन्ये त्वयि निमग्नं। कथं त्वन्निमग्नम् अस्मिन् सप्तमी कल्पयितुं शक्यते? द्वेर्महाभाग त्वन्निमग्नं त्वयि निमग्नं। त्वन्निमग्नं त्वयि निमग्नं और त्वया उदितं जगत् बिम्बवर्जं भवति। तत्र बिम्बवर्जं बिम्बे सति एव प्रतिबिम्बः भवति इति लोकप्रसिद्धिः लोकरूढिः तत् निवारणाय कथयति। स्मृतौ स्वप्न संप्रथन कल्प संकल्पादौ बिम्बं विनापि प्रतिबिम्ब बोधनात्। तत्र प्रतिबिम्बः बिम्बं विनापि भवति, अतैव बिम्बवर्जं यथा तत्र भवति तथैव इहापि बिम्बं विनापि त्वयि निमग्नं त्वया उदितं जगत् प्रतिबिम्बाकारः बिम्बं विनैव प्रतिबिम्बाकारः भवति। ये अनाख्य दशायाम् अनाख्य भाषाक्रमे बिम्ब प्रतिबिम्ब तारतम्यं नावशिष्ट। तत्र केवलं भासते, तत्र केवलं ज्ञप्तिमात्रं भाषामात्रं तत् जगत् भवति। श्रद्धालूनां विदुषाम् अध्येत्रीणां च सन्तोषाय न खलु द्वेषाय भवेत्। तत्र सम्बोधनं पदं भवति। नात्ययः शिष्टाचारस्य अत्ययः नास्ति इति मनसि कृत्वा मन्ये तत्र हे अम्ब वागेव अस्याः कारणं विश्ववृत्तेः इति स्थित्या शब्दब्रह्मातीत परब्रह्मरूपे स्मृतौ यत् स्मृतं वस्तु तथ्यं बिम्बितं प्रतिबिम्बितं स्फुरति यच्च स्वप्न संप्रथनकल्पयोः स्वप्न संप्रथनं च संकल्पश्च इति तौ तयोः यत् स्फुरति तद् बिम्बवर्जम् एव। संविधि अनाभासितं वस्तु न भासेत
जाड्यापत्ति। तो अनाभासितवस्तुः भवति अनाख्य और भाषाक्रमे। अनाख्यक्रमे यद्भवति तत्र संविधि अनाभासितं वस्तुः न भासेति चेत् तत्र तन्न सम्भवति। तत्र संविधि जाड्यापत्तिः जाड्यत्वं भवितुं न शक्नोति। भासितं च अविच्छेदेनैव भासेत्। यदि न भासते तो तर्हि तत्र जाड्यत्वं प्रसज्येत, और यदि भासति अविच्छेदेनैव भासेत। कार्ष्ण्येन सम्पूर्णं अंशमात्रं कृत्वा तस्य भासा न भवति। तत्सर्वं सृष्टि स्थिति लय तदनन्तरं भवति अनाख्यक्रमः। भासाक्रमदिशा अत्र ये अस्य श्लोकस्य बिम्ब प्रतिबिम्ब बिम्बवर्ज्य प्रतिबिम्बरीत्या अस्य निरभासः समीचीनं प्रतीयते। संविदैव ग्राह्यग्राहकभेदो भास्यते यद आन्तरबुद्धिसंज्ञं ज्ञानं भवेत्। यत् संवित् प्रमेययोः मध्यवर्तिर्भवतु अयं भावः। अत्र उदाहरणं दीयते। विरहिणः पुरुषस्य स्त्रिया वा संकल्पादो बिम्बाभावात् तीव्रदरस्मरणादिनिमित्तकम् आन्तरं स्मरणं कान्ता प्रतिबिम्बावभासनं पुरुषप्रतिबिम्बावभासनं वा भवेत् भवत्येव। एवमेव स्वप्नादो बिम्बाभावेऽपि प्रतिबिम्बभानं जायते। अतो देवस्य शिवस्य ज्ञानेच्छाक्रियादयः शक्तियो विश्वप्रतिबिम्बने निमित्तकारणानि स्युः। तो अत्र दर्पण दृश्यमान नगरी तुल्यं निजान्तरगतं यत् उक्तं तत् दर्पण दृश्यमान नगरी तुल्यम्। इति तुल्यम् इति पदेन बहिर्भावः अन्तः भावः उभयोः व्यावर्तनम्। विश्वं कस्मिन् प्रतिबिम्ब्यते? दर्पण दृश्यमान नगरी तुल्यं। तो दर्पणे दर्पणस्य नगर्याः अन्तर्वर्तित्वात् और तत्र दर्पणे दर्पणस्य चक्षुरादि ग्राह्यत्वात् दर्पणस्य प्रतिबिम्बस्य और प्रतिबिम्बितस्य नगर्याः चक्षु ग्राह्यत्वात् तत्र बिम्ब प्रतिबिम्ब तारतम्यं तत्र वर्तते। तद्वद अत्र न भवति। भगवती एव स्वतः स्वतः बिम्बं विना एव प्रतिबिम्बत्वेन जगतीं बुद्ध्यादौ प्रतिबिम्बितुं समर्था इत्येवस्य निगूढोऽभिप्रायः। तत्र कश्चित् उदाहरणं स्यात्। तो संकल्प मनोरथादौ और द्वितीयः स्वप्नादौ अपि बिम्बं विना एव प्रतिबिम्बः भवति। प्रतिफलितं यत् शक्यैव स्वान्तरमगनं जगत् स्वेच्छया उद्ध्रियते तत्र अन्यस्य कर्तृत्वाभावात् इति बिम्बापेक्षा नास्त्येव इति तारतम्यम्। स्वप्न दृष्टस्य सदुक्ति संभावनां निरसन कल्पनायाश्च मृषात्वम् अपनुदन्। तो तत्र संयत्र गारुड मंत्र जापोपशान्तः संवित यद्भवता तत्र स्वप्नस्य दृष्टान्ते यत्र बिम्बं विनापि प्रतिबिम्बः इति प्रोक्तम् और तत्र मनोरथादौ यत् प्रोक्तं तो तत्र तस्य कश्चित् उदाहरणं न भवति। तस्य निश्चितं तस्य नियमः नास्ति। और तो तत्र कथं भवति? गारुडमन्त्रादिवत् यथा गारुडीः सर्पदष्टं विष तस्य सर्पविषं संहर्तुं स्वयं आत्मानं गरुडाकारं ध्यात्वा तत् विषादीन् शमयति गारुडमन्त्रान् प्रयुङ्क्ते। एवमेव अहमर्थत्वेन स्वयं भगवती एव विश्वादि आकारेण विराजमान विश्वाद्याकारं विश्वाकारं स्वस्मिन् निमज्य स्वयं स्वस्मिन् प्रविलापयति स्वतश्च तं विश्वं सृजति। ओ- ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्था ववासिने क्षणं यन्ति साय